पवन्तमयमुद्वहन् यदुकुलोद्वहो निःसरन् ददर्श गगनोज्जल जलभरां कलिन्दात्मजाम्। अहो सलिलसञ्चयः स पुनरैन्द्रजालोदितो जलौघैव तत्क्षणात् प्रबदमेयताम् आययौ। प्रसुप्तपशुपालिकां निभृतमारुतद्बालिकाम् अपावृतकवाटिकां पशुपवाटिकामाविशन् भवन्तमयमर्पयन् प्रसवतल्पके तत्पदात् वहन् कपटकन्यकां स्वपुरमागतो वेगतः। ततस्त्वदनुजारवक्षपितनिद्रवेगद्रवत् भटोत्करनिवेदित प्रसववार्तयैवात्तिमान् विमुक्तचिकुरोत्करस्त्वरितमापदन् भोजराड् अदृष्टैव दृष्टवान् भगिनिकाकरे कन्यकां। ध्रुवं कपटशालिनो मधुहरस्य माया भवेत् असाविति किशोरिकां भगिनिकाकरालिङ्गितां द्विपो नलिनिकान्तरादिव मृणालिकामाक्षिपन् अयं त्वदनुजामजाम् उपलपट्टके पिष्टवान्। तथो भवतुपासको झटिति मृत्युपाशादिव प्रमुच्य तरसैव सा समधिरूढरूपान्तरा अधस्तलमजग्मुषी विकसदष्टबाहुस्फुरन् महायुधमहो गता किल विहाय सादित्युते। नृशंसतरकंसते किमु मया विनिष्पिष्टया बभूव भवदन्धकः क्वचन चिन्त्यतां ते हितम् इति त्वदनुजा विभो कलमुदीर्यतं जग्मुषी मरुद्गणपणायिता भुवि च मन्दिरान्येयुषी। अम्मे नारायणा देवी नारायण लक्ष्मी नारायण भद्रे नारायण। अम्मे नारायणा देवी नारायण लक्ष्मी नारायण भद्रे नारायण। आदिपराशक्ति की जय। सर्वत्र गोविन्दनाम सङ्कीर्तनं गोविन्दा गोविन्दा। निशंसतरकंसते किमु मया विनिष्पिष्टया बभूव भवदन्धकः क्वचन चिन्त्यतां ते हितम् इति त्वदनुजा विभो कलमुदीर्यतं जग्मुषी मरुद्गणपणायिता भुवि च मन्दिरान्येयुषी। प्रगे पुनरगात्मजा वचनमीरिता भूभुजा प्रलम्बबखपूतना प्रमुखदानवामानिनः भवन्निधनकाम्यया जगदि बभ्रमुर्निर्भयाः कुमारकविमारकाः किमिव दुष्करं निष्कृपैः। ततः पशुपमन्दिरे त्वयि मुकुन्दनन्दप्रिया प्रसूदिशयने शये रुदति किञ्चिदञ्जत्पदे विबुध्यवनिदा जनैस्तनयसम्भवे घोषिते मुदा किमु वदाम्यहो सकलमाकुलं गोकुलम्। अहो खलु यशोदया नवकलाय चेतोहरं भवन्तमलमन्तिके प्रथममाभिवन्द्यादृशा पुनस्तनभरं निजं सपदि पाययन्त्या मुदा मनोहरतनुस्पृशा जगति पुण्यवन्तो जिताः। भवत्कुशलकाम्यया स खलु नन्दगोपस्तदा प्रमोदभरसङ्कुलो द्विजकुलाय किन्ना ददात्। तथैव पशुपालका किमु न मङ्गलं ते निरे जगत्त्रितयमङ्गल त्वमिह पाहि मामामयात्। सर्वत्र गोविन्दनामसङ्कीर्तनं गोविन्द गोविन्द।